नमः सहमानाय व्याधिना व्याधिनीनां पदले नमो नमः ककुभाय निषङ्गिने सेनानां पदले नमो नमो निषङ्गिने युधमते तस्कराणां पदले नमो नमो वञ्जते परिवञ्जते सूत्याय च सरस्याय च नमो नाट्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्र्याय च दप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे हनीयसे पदये नमो नमो भवस्य हेत्ये जगदां पदये नमो नमो रुद्राणाददाविने क्षेत्राणां पदये नमो नमः सूताय हन्त्याय वनानां पदये नमो नमो रोहिताय स्थपदये वृक्षाणां पदये नमो नमो मन्त्रिणे वानिजाय कक्षाणां पदये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पदये नमो नमः उच्चैर्घोषाय नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहेरुभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषकृभ्यो धन्वकृभ्यश्च वो नमो नमः मृगयुभ्यश्वरेभ्यश्च वो नमो नमः श्वाभ्यश्वपरेभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शशिकण्ठाय च नमः कपर्दिने च व्युप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च विविष्टाय च नमो मीढुष्टमाय च सुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जराय च नमः शीघ्रियाय च ीभ्याय च नमः ऊर्म्याय च वस्मन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो क्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरथाय च नमः शूराय च मभिन्दवे च नमो धर्मिणे च वरोधिने च नमो बिल्मिने च गवदिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनुन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च शुधिमते च नमस्तीक्ष्णे च वेचारुधिने च नमः स्वारुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः स्वाहा स्वाहा संसृष्टं धनमभयो समाकृतमस्मभ्यो दत्तां वरुणश्च मन्युः धियं दधानाहृदलेषु यत्र वः पराजितासो अपनिलयन्तां स्वाहा बिभर्षि विभूतमुत्तरम् कर्त्वानो वन्योऽसह मेत्येधि महाधनस्य पुरुहूत संसृति स्वाहा ॐ ह्रीं ग्रों यं यं रं रं खें खें ॐ ह्रीं हरिमर्कटमर्कटाय स्वाहा स्वाहा संसृष्टं धनभयो समाकृतमस्मभ्यो दत्तां वरुणश्च मन्युः धियं दधानाहृदलेषु यत्र वः पराजितासो अपनिलयन्तां स्वाहा स्कन्धनमभयो समाकृतमस्मभ्यो दत्तां वरुणश्च मन्युः धियं दधानाहृदलेषु यत्र वः पराजितासो अपनिलयन्तां स्वाहा ॐ ह्रीं ग्रों यं यं रं रं खें खें ॐ ह्रीं हरिमर्कटमर्कटाय स्वाहा स्वाहा संसृष्टं धनमभयो समाकृतमस्मभ्यो दत्तां वरुणश्च मन्युः
भियन्ददाना हृदयेषु शत्रवः पराजितासो अपनिलयन्तां स्वाहा धन्वनागा धन्वनादिन्दयेम धन्वनादेवना समदोदयेम धनुष्यत्रोरपकामं कृणोति धन्वना सर्वा प्रतिशोदयेम स्वाहा यं यं रं रं खें खें ॐ ह्रीं हरिमर्कटमर्कटाय स्वाहा स्वाहा संसृष्टं धनं भयो समाकृतमस्मभ्यो दत्तां वरुणस्य मन्युः भियन्ददाना हृदयेषु शत्रवः पराजितासो अपनिलयन्तां स्वाहा यो बाहुदा मनसा यश्च वाचा यो ब्रह्मणा कर्मणा द्वेष्टि देवाः यश्रुतेन हृदयेनेष्टदा तस्येन्द्रवज्रेण शिरश्चिनद्भिः स्वाहा यजमानस्य इष्टं दत्त्वा अरिष्टं भण्यय भण्यय स्वाहा ओमां ह्रीं क्रों यं यं रं रं खें खें ॐ ह्रीं हरिमर्कटमर्कटाय स्वाहा स्वाहा मण्ड्युराजाय विद्महे तामसपुत्राय धीमहि तन्नो मन्युः प्रचोदयात् स्वाहा आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् स्वाहा आञ्जनेयाय इदं नमः तदङ्गत्वेन यजमानस्य जन्मनक्षत्रवशात् जन्मराशिवशात् नामनक्षत्रवशात् नामराशिवशात् जन्मांशवशात् नामांशवशात् जन्मलग्नवशात् नामलग्नवशात् गोचारवशात् अष्टकवर्गवशात् महर्दशवशात् विदशवशात् सूक्ष्मदशवशात् अन्तर्दशवशात् ये ग्रहाः अरिष्टस्थानेषु स्थिताः तेषां ग्रहाणामत्यन्त आनुकूल्यता बलसिद्ध्यर्थो तैस्तैः क्रियमाण करिष्यमाण सूचितागामि वर्तमान वर्तिष्यमाण सैगुंसेः पुरुषं जगत् शिवेन वचसा त्वा गिरिजाच्छापदामसि यथा नः सर्वमिज्जगदक्ष्मगो सुपनासतो अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक अहेगुश्च सर्वाण्यम्भरन् सर्वाश्रजातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः मङ्गलः एचेमागो रुद्राभितो दिक्षुश्रुता सहस्रशो वैशागुहेरयीमहे असौ यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपादृशन्नदृशन्नुदहार्यः उदयनं विश्वाभूतानि सदृष्टो मृळयातनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अथोजस्य दत्त्वानो हन्देभ्यो करन्नमः प्रपञ्चधन्वनस्मभुभजोरात्नियोज्याम् याश्चजयस्तजवः पराभगवो वप अवदत्य धनस्त्वगुं सहस्राक्षजते शुधे निषेद्य शल्यानाम् मुखाशवो नः सुमना भव विद्यन्धनः कवर्तिनो विशल्यो मानवागो उता अनेशन्नस्येषव आभुरस्किर्जङ्गतिः याते हे धर्मेष्टमहस्ते बभूवते धनुः तयास्मान् विश्वदस्मयक्ष्मया परिभुजा नमस्ते अस्वायुधायानाददाय धृष्णवे उभाभ्यामुदरे नमो बाहुभ्याम् तव धन्वने परिते धन्वनो हेतिरस्मान् मृणक्तु विश्वदः अधोज